प्रकृते नमः ॐ विकृते नमः ॐ विद्याये नमः ॐ सर्वभूत हितप्रदायै नमः ॐ श्रद्धाये नमः ॐ विभूत्यै नमः ॐ सुरभ्ये नमः ॐ परमात्मिकाये नमः ॐ वाचे नमः पद्मालयाये नमः ॐ पद्माये नमः ॐ शुचये नमः ॐ स्वाहाय नमः ॐ स्वधाय नमः ॐ सुधाय नमः ॐ धन्याय नमः ॐ हिरण्मये नमः ॐ लक्ष्म्ये नमः ॐ नित्यपुष्टाय नमः ॐ विभावर्ये नमः ॐ आदित्ये नमः ॐ दे नमः ॐ दीप्ताय नमः ॐ वसुधाये नमः ॐ वसुधारिण्ये नमः ॐ कमलाय नमः ॐ कान्ताय नमः कामाक्षे नमः ॐ कमलसम्भवाय नमः ॐ अनुग्रहप्रदाय नमः ॐ बुद्धये नमः ॐ अनघाय नमः ॐ हरिवल्लभाय नमः ॐ अशोकाय नमः ॐ अमृताय नमः ॐ दीप्ताय नमः ॐ लोकशोकविनाशिन्ये नमः ॐ धर्मनिलयाये नमः ॐ करुणाये नमः ॐ लोकमात्रे नमः ॐ पद्मप्रियाये नमः ॐ पद्महस्ताये नमः ॐ पद्माक्षे नमः ॐ पद्मसुन्दर्ये नमः पद्मोद्भवाय नमः ओम पद्ममुख्ये नमः ओम पद्मनाभप्रियाय नमः ओम रमाय नमः ओम पद्ममालाधराय नमः ओम देव्ये नमः ओम पद्मिन्ये नमः ओम पद्मगंधिन्ये नमः ॐ पुण्यगन्धाय नमः ॐ सुप्रसन्नाय नमः ॐ प्रसादाभिमुख्ये नमः ॐ प्रभायै नमः ॐ चन्द्रवदनाय नमः ॐ चन्द्राय नमः ॐ चन्द्रसहदर्ये नमः ॐ चतुर्भुजाय नमः चन्द्ररूपा नमः ॐ इन्दिराय नमः ॐ इन्दुशीतलाय नमः ॐ आह्लादजनन्ये नमः ॐ पुष्ट्ये नमः ॐ शिवाय नमः ॐ शिवाकर्ये नमः ॐ सत्ये नमः ॐ विमलाय नमः ॐ विश्वजनन्ये नमः ॐ तुष्टये नमः ॐ दारिद्र्यनाशिन्ये नमः ॐ प्रीतिपुष्करिण्ये नमः ॐ शान्तायै नमः ॐ शुक्लमाल्याम्बराय नमः ॐ श्रिये नमः ॐ भास्कर्ये नमः ॐ बिल्वलिलयाय नमः ॐ वरारोहाय नमः ॐ यशस्विन्ये नमः ॐ वसुन्धराय नमः ॐ उदाराङ्गाय नमः ॐ हरिण्ये नमः ॐ हेममालिन्ये नमः ॐ धनधान्यकर्ये नमः ॐ सिद्धये नमः ॐ स्त्रैण्यसौम्याय नमः ॐ शुभप्रदाय नमः ॐ नृपवेष्मगतानन्दाय नमः ॐ वरलक्ष्म्ये नमः ॐ वसुप्रदाय नमः ॐ शुभाय नमः ॐ हिरण्यप्राकाराय नमः ॐ समुद्रतनयाय नमः ॐ जयाय नमः ॐ मङ्गलाय नमः ॐ विष्णुवक्षस्थलस्थिताय नमः ॐ विष्णुपत्न्ये नमः ॐ प्रसन्नाक्ष्ये नमः ॐ नारायणसमाश्रिताय नमः ॐ दारिद्र्यध्वंसिन्ये नमः ॐ देव्ये नमः ॐ पद्रवनिवारिण्ये नमः ॐ नवदुर्गायै नमः ॐ महाकाळ्ये नमः ॐ ब्रह्मविष्णुशिवात्मिकाय नमः ॐ त्रिकालज्ञानसम्पन्नाय नमः ॐ भुवनेश्वर्ये नमः श्रीलक्ष्मी अष्टोत्तरशतनामावसम्पूर्णा